श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 81। स्निग्धां मुग्धां सततमपितां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहम् पार्थप्रीत्यै पुनरपि मनागास्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो सन्विधायागतो भूः। भद्रां भद्रां भवदवरजां कौरवेनार्थ्यमानां त्वद्वाचा तामहृतकुहणामस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्ती सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरथ ते देवसन्दर्तनाद्याः तत्सोदर्यां वरद भवतः सापि पैतृष्वसेयी पार्थाद्यैरपि अकृतलवणं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौमदुश्चेष्टितानि स्मृतायातं पक्षिप्रवरम् अधिरूढस्त्वमगमो वहन्नङ्के भामाम् उपवनमिवारातिभवनं विभिन्दन् दुर्गाणि त्रिटितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषम् अकुरुता शोणितपुरम् मुरस्त्वां पञ्चास्यो झलदिवनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरा मंशु भवता चतुर्दन्तैर्दन्तावलपतिभिरिन्दाणसमरं रथाङ्गेन छित्त्वा नरकमकरोस्तीर्णनरकम् स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिघयितनागान्निजपुरं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिं च विपुलम् भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवं शक्राद्यैर्महितः समण्डयितयात्युत्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोषरीदृश इति व्याख्यातुमेवाकृताः कल्पद्रुं सत्यभामा भवनभुवि सृजन् द्व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुः लालयन् केलिभेदैः आश्चर्यान्नारदालोकित विविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश तनयान् पाहि वातालयेश। श्रीकृष्णाय परब्रह्मणे नमः।